हिरण्यगर्भाभ्यां नमः शशिफलदाभ्यां नमः मातृपितृचरणकमलभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः सर्वे देवभ्यो नमः सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ओम समुखस्य दन्तस्य कपिलो जगत्कर्णकः लंबोदरस्य विकटो विघ्नासो विनायकः धूम्रकेतो गणाध्यक्षः बालचन्द्रो गजाननः द्वादशेतानि नामानि यावने शृणुयामि विद्यारम्भे विवाहे च प्रवेशे निगमे तदा संग्रामे संकटे चैव विघ्नस्तस्य न जायते शुक्लावरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीष्टसिद्ध्यर्थः पूजितो यशुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। सर्वदा सर्वकार्येषु नास्तिकेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनोहरि तदेव लग्नं सूर्यं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे ते गृहयुगं स्मरामि लाभस्ते धाम जयस्ते धाम कुदस्ते धाम पराजयः तेषामिन्दे वरस्यामो हृदयस्थो जनार्दनः चन्द्रयोगेश्वर कृष्णो चन्द्रकातो धनुर्धरः तत्र श्री विजयो भूतिर्ध्रुवानेतिर्मतिर्मम अनन्याश्चिन्तयन्तो मां पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमः वहाम्यहम् स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यां प्रजाशरणं भरे सर्वे स्वारम्भकार्येषु त्रयस्ते भुवनेश्वराः देवादिसन्तु न सिद्धे ब्रह्मेदान जनार्दन विश्वे सम्माधवं दण्डें दण्डपाणिं च भैरवं वन्दे महागङ्गां भवानीं मणिकर्णिकां वक्रतुण्डमहाकायः सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं गुरुं भानो ब्रह्म विष्णु महेश्वर सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये धर्मकामार्थसिद्धये इष्टकामार्थसिद्धये ॐ सिद्धिबुद्धिदैताय श्री